दि भगवद्गीता केण्टो सवन् अथ सप्तमोऽध्यायः श्रीभगवानुवाच मय्यासक्तमना योगं युञ्जन्मदाश्रयः असंशयं समग्रं माम् यथा ज्ञास्यसितशृणु ज्ञानं तेहं स विज्ञानम् इदं वक्ष्याम् अशेषतः यज्ञात्वा नेहभूयोऽन्यः ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यथताम् अपि सिद्धानां कश्चन मां वेत्तितत्त्वतः भूमिरापो नलो वायुः खं मनो बुधिरेव च अहङ्कार इतीयं मे भिन्ना प्रकृतिरष्टधाम् अपरेयं यतस्त्वन्यां। प्रकृतिमिधि में परा जीवभूतां महाबाहो ये धार्यते जगत ये तद्योनी भूता नी भूतानी सर्वानीत युपधार रये आहम् कृष्णस्य जगता हैं मत्तः परतरं नान्यते किञ्चिदस्ति धनञ्जय मयि सर्वम् इदं प्रोतं सूत्रे मणिगणादिव रसोऽहमप्सु कौन्तेया प्रभास्मि शशिसूर्जयोः प्रणवः सर्ववेदेषु शब्दखे पौरुषं नृषु पुण्यो गन्धपृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि सनातनम् बुद्धिर्बुद्धिमताम् अस्मि तेजस्तेजस्विनामहम् बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभाम् एचैव सात्त्विका भावा राजसास्ताम असाश्चये मत् एव इति तान् विद्धि नत्वहं तेषुते मयि त्रिबिर गुणामयर्भावैहि येभिर् सर्वमिदं जगते मोहितं नाभिजानाति मामेभ्यः परमव्ययम् दैवीश्येषा गुणमयी मम माया दुरत्यया मामेवजे प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते न राधमाः मायपसृतज्ञाना आसुरं भवमाश्रिताः चतुर्विधा भजन्ते मां जना सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरदर्षभ तेषां ज्ञानी अनित्ययुक्त एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहम् अस च मम प्रियः उदाराः सर्वजेवैते ज्ञानीत्वात्मैव मे मतम् आस्तितः सह युक्तात्मा मामेवानुत्तमां गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति समः आत्मा सुदुर्लभः कामैस्तैस्तैर्हृतज्ञानाः अन्यदेवताः तं तम् अनियममास्थाय प्रकृत्या नियता स्वया यो यो याम याम तनु हे श्रद्धा या चितुमिच्छति तस्या तस्या चलाम श्रद्धाम तामे वा विधाम यहम् सत्या श्रद्धा या च तत्कामान माजय विहितानितान् अंतवत्पलम तेषां तद्भवत् देवान देवयजो जांती मदभक्ता जान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन््यन्ते मामबुद्धयः परं भावम् अजानन्तो ममाव्ययमनुत्तमम् नासं प्रकाशः सर्वस्य योगमायासमावृतः मूढोऽयं नाभिजानाति लोको माम् अजमव्ययम् वेदाहम् असमतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप त्वं त्वन्तगतं पापम् जनानां पुण्यकर्मणा ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृष्णम् अध्यात्मं कर्म चाखिलम् साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते वि ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णाजुन संवाद ज्ञान विज्ञान योगो नाम सप्तम